इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः पुनीतत्रिपाठी। आदौ मुख्यवार्ताः। प्रधानमन्त्रिणा श्रीनरेन्द्रमोदिना अद्य गोवायां भारतीयोर्जा सप्ताह कार्यक्रमस्य उद्घाटनं कृतम्। उत्तराखण्ड सर्वकारेण यूसीसी इति समान नागरिक संहिता विधेयकं विधानसभायाः सदनपटले परिचर्चायै उपस्थापितम्। लोकसभायाम् एषमः जम्मूकश्मीर स्थानीय निकाय विधिसंशोधन विधेयकम् अद्य पारितम्। मध्यप्रदेशस्य हरदायाम् अद्य अग्निक्रीडनक निर्माणशालायां दुरापन्नेन विस्फोटेन 6 जनाः मृताः, नैके जनाश्च व्रणिताः सूच्यन्ते। अपि च 19 वयोमितानां पुरुषाणां क्रिकेट विश्वचषकीय प्रतिस्पर्धा बेनोनी बिलोमूर पार्क क्रीडाङ्गणे प्रचलतितराम्। अथ वार्ताः विस्तरेण। प्रधानमन्त्रिणा श्रीनरेन्द्रमोदिना अद्य गोवायां भारतीयोर्जा सप्ताह कार्यक्रमस्य उद्घाटनं कृतम्। एतद् ऊर्जा सम्मेलनं भारतस्य एकमेव तादृश्य सर्वव्यापि ऊर्जा प्रदर्शनी महासम्मेलनम् अस्ति यद्वि भारतस्य समग्रोर्जाध्येय लक्ष्याणाम् अधिगमनार्थम् उत्प्रेरयति, सर्वा ऊर्जा श्रृङ्खलाश्च युगपदेव एकत्रीकरोति। अत्रावसरे प्रधानमन्त्रिणा मोदिना प्रसन्नता प्रकटिता यत् एतत् ऊर्जा सम्मेलनम् ऊर्जस्वले गोवाराज्ये समायोज्यते। गोवाराज्यं हि स्थायि भविष्यस्य पर्यावरणस्य ऊर्जसां च विषये परिचर्चार्थम् अत्यन्तमेव उपयुक्तं स्थानम् अस्ति इत्यपि श्रीमोदिना प्रतिपादितम्। अमुना विश्वासः प्रकटितः यत् सम्मेलनावसरे गोवायां ये वैदेशिकाः आतिथ्य एकत्रीभूताः सन्ति ते समेऽपि ऊर्जासप्ताह सम्मेलनविषयेण गोवाराज्यस्य आजीवनं स्मरणानि सन्नेष्यन्ति। अपि च प्रधानमन्त्रिणा अग्रे उल्लेखितं यत् भारतं विश्वस्मिन्नपि विश्वे तैलेन्धनस्य, महानशीय वात्येन्धनस्य, ऊर्जासाञ्च बृहत्तमः उपभोक्तृदेशः वर्तते। अमुना भणितं यत् भारतं चतुर्थं बृहत्तमं LNG शिलातैल प्राकृतिक वात्येन्धनस्य आयातकं राष्ट्रम् अस्ति। वाहनानाञ्चापि बृहत्तरं आपणकम् इति विक्रयकेन्द्रम् अस्ति। अत्रावसरे मोदिना देशे वैद्युतीकृतानां वाहनानाम् आवश्यकतापि सविशेषम् उल्लेखिता। सहैव प्रधानमन्त्रिणा सद्योख्यापिते वित्तसंकल्पनापत्रे आधारिक संरचनानां कृते 11 लक्ष कोटि रूप्यकाणाम् आवंटनम् अपि समुल्लेखितम्। यस्य राशेः बृहत् भागः ऊर्जा क्षेत्राय प्रकल्पयिष्यते। अस्य ऊर्जा सप्ताह महासम्मेलनस्य उद्देश्यं देशे नवीनोर्जा प्रकल्पानां प्रोत्साहनं प्रवर्धनं चास्ति। अस्मिन् ऊर्जा सप्ताह समारोहे प्रायशः विभिन्न देशानां 17 ऊर्जा मन्त्रिणाम् उपस्थितिः सम्भाव्यते। एवमेव 35,000 प्रतिभागिनः 900 ऊर्जा प्रकल्प प्रदर्शकाः उपस्थास्यन्ति। अथ चात्र 6 प्रमुखाणां देशानां कैनाडा, जर्मनी, नीदरलैंड, रूस, ब्रिटेन, अमेरिका चेत्येतेषां विशिष्टा मण्डपाः सज्जिताः भविष्यन्ति। उत्तराखण्ड सर्वकारेण यूसीसी इति समान नागरिक संहिता विधेयकं विधानसभायाः सदनस्य पटले स्थापितम्। सदने प्रस्तुतेरन्तरम् एव विपक्षिदलेन विधेयकं पठितुं समयः याचितः, यस्य विधानसभाध्यक्षेण ऋतु खण्डूरी भूषणेन अनुमतिः प्रदत्ता। तदनन्तरं सदनस्य कार्याचरणं मध्याह्ने 2 वादनं यावत् स्थगितम्। राज्यस्य मन्त्रिणा डॉक्टर धनसिंह रावतेन समान नागरिक संहिता विधेयकस्य प्रत्युत्तरे उक्तं यत् राज्य विधानसभायाम् अस्य विधेयकस्य प्रस्तुतिरेव देशस्य कृते महत्वपूर्ण निर्णयः वर्तते। तत्रैव नेता प्रतिपक्षेण यशपाल आर्येण उक्तं यत् यूसीसी इति विधेयकं पठितुं न्यूनः समयः एव प्रदत्तः वर्तते। विधानसभाध्यक्षया ऋतु खण्डूरी भूषण इत्यनया उक्तं यत् यूसीसी विधेयके चर्चायै पर्याप्तसमयः प्रदास्यते, अपि च आवश्यकतानुसारम् एव सदनस्य कार्याचरणम् अग्रेपि वर्धितुं शक्यते। लोकसभायाम् एषमः जम्मूकश्मीर स्थानीय निकाय विधिसंशोधन विधेयकम् अद्य पारितम्। विधेयकेनानेन 89-19 वर्षीय जम्मूकश्मीर पंचायती राजाधिनियमेषु
कतिपयेषु 2000तमवर्षीय जम्मूकश्मीर नगरपालिका प्रावधानेषु च संशोधनानि विधास्यन्ते। अस्य संशोधित विधेयकस्य उद्देश्यः केन्द्रशासिते जम्वां कश्मीरे च पञ्चायत स्तरेषु नगरपालिकासु च अन्य पश्चिमवर्ती वर्गीय जनेभ्यः आरक्षण प्रदानं, स्थानीय निकाय विधि नियमेषु च स्थिरता प्रदानं वर्तते। अस्मिन् विधेयके प्रतिपादनं कुर्वता गृहराज्यमन्त्रिणा नित्यानन्द रायेण उक्तं यत् सम्प्रति जम्मूकश्मीरे पश्चिमवर्ती वर्गीय जनेभ्यः न्यायप्रदानं करिष्यते। इतः पूर्वम् इमे जनाः उपेक्षिताः आसन्। अमुना प्रोक्तं यत् 77-300तम्याः धारायाः अपाकरणानन्तरं जम्मूकश्मीरं विकासपथे प्रवर्धते। अनेन संशोधितेन विधेयकेन पश्चिमवर्ती वर्गस्य जनेभ्योऽपि स्थानीय निकायेषु आरक्षणम् उपलब्धं भविष्यति। अनेन प्रतिपादितं यत् संविधानस्य अनुसारेण स्थानीय निकायेषु निर्वाचनस्य सामर्थ्यं राज्य निर्वाचनायोगस्य पार्श्वे वर्तितव्यम्। यद्यपि सम्प्रति एतदधिकारः जम्मूकश्मीरे वर्तमान विधिनियमानाम् अनुसारेण मुख्य निर्वाचनाधिकारिणः पार्श्वे वर्तते, गृहराज्यमन्त्रिणा विधेयकमिदं प्रगतिकरं प्रोक्तम्। प्रियाः श्रोतारः, संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज़ ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। मध्यप्रदेशस्य हरदायाम् अद्य विस्फोटक निर्माणशालायां विस्फोटेन समीपस्थेषु गृहेषु अग्निकाण्डम् अभवत्। एषा निर्माणशाला बैरागढ़ ग्रामे मगरधा मार्गे अवैधरूपेण सञ्चालितम् आसीत्। अस्यां दुर्घटनायां 6 जनाः मृताः, 50तोप्यधिकाः व्रणिताः सन्ति इति सूच्यते। दुर्घटनास्थले सहायोद्धारकार्यं सुतरां विधीयते। प्रशासनेन समीपस्थानि गृहाणि रिक्तं कारितानि अपि च व्रणिताः चिकित्सालये प्रेषिताः। मुख्यमन्त्रिणा डॉक्टर मोहन यादवेन दुर्घटनायां तत्क्षणमेव संज्ञानं स्वीकुर्वता मन्त्रिणम् उदय प्रताप सिंहम्, आरक्षिमहानिदेशकं होमगार्ड अरविन्द कुमारं समेत्य अतिरिक्त मुख्य सचिवं ACS अजीत केशरीं च उदग्रविमानेन गन्तुं निर्देशः प्रदत्तः। भोपाल इंदौर नगर्योः चिकित्सा महाविद्यालयान् आवश्यकतानुसारं सज्जतायाः निर्देशोऽपि प्रदत्तः वर्तते। हरदा आरक्षि अधीक्षकेन संजीव कंचनेन ख्यापितं यत् बैरागढ़ ग्राम क्षेत्रस्य मगरधा मार्गे स्थिते निर्माणशालायाम् अद्य प्रातः विस्फोटानन्तरं क्षेत्रं कृष्णधूम्रेणाच्छादितः जातः। प्राप्तसूचनानन्तरम् अग्निशमन विभागस्य यानानि तत्क्षणमेव प्रेषितानि। अग्निकाण्डस्य कारणम् अधुना यावत् नैवाभिज्ञातम्। खेलमन्त्रिणा अनुराग सिंह ठाकुरः अद्य नवदिल्ल्यां प्रथमां बिम्स्टेक एक्वाटिक विजेतृ स्पर्धाम् उद्घाटितवान्। अस्यां विजेतृ स्पर्धायां दक्षिण पूर्वैशिया महाद्वीपाय 7 देशाः, ये खलु बिम्स्टेक समुदायस्य सदस्याः सन्ति, ते सर्वे पृथक् पृथक् स्पर्धासु स्पर्धिष्यन्ते। उद्घाटन कार्यक्रमे समुपस्थितान् जनान् सम्बोधयन् श्री ठाकुर उक्तवान् यत् इमाः क्रीडा स्पर्धाः बिम्स्टेक सदस्य देशानां संयुक्त समृद्धये, निष्पक्षतायै, पारस्परिकं च सम्मानार्थं मञ्चत्वेन कार्यं कुर्वते। प्रधानमन्त्री श्री नरेन्द्र मोदी ब्रिटेन देशस्य राज्ञः चार्ल्स तृतीयस्य शीघ्रमेव स्वास्थ्यलाभाय मङ्गलकामना प्रकटयत्। 19 वर्षवयोमितानां पुरुषाणां क्रिकेट विश्वचषक प्रतिस्पर्धायां बेनोनी बिलोमूर पार्क क्रीडाङ्गणे दक्षिणाफ्रिकां विरुध्य पणकं विजित्य भारतेन प्रथमं कन्दुकक्षेपणं प्रचितम् अस्ति। अस्यां क्रीडायां दक्षिणाफ्रिकादलेन आहत्य 45-200 धावनाङ्काः समर्जिताः सन्ति। वार्ताः प्राप्तिं यावत् लक्ष्यम् अनुसरता भारतीयदलेन 8 कन्दुकक्षेपचक्रेषु 22 धावनाङ्काः अर्जिताः सन्ति इति वार्ताः।